श्रीलक्ष्मीनारायणकवचं। श्रीगणेशाय नमः। श्रीभैरव उवाच। अधुना देवि वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया। श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः। यं धृत्वा भगवान् देवः प्रसीदति परः पुमान्। यस्य धारणमात्रेण ब्रह्मालोकपितामहः। ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः। सूर्यस्तेजो निधिर्देवी चन्द्रमस्तारकेश्वरः। वायुश्च बलवान् लोके वरुणो यादसां पतिः। कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः। यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान्। जघान रावणादीश्च किं वक्ष्येऽहमतः परं। कवचस्यास्य सुभगे कथितोऽयं मुनिः शिवः। त्रिष्टुप्छन्दो देवता च लक्ष्मीनारायणो मतः। रमाबीजं पराशक्तिस्तारं कीलकमीश्वरी। भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः। ॐ अस्य श्रीलक्ष्मीनारायणकवचस्य शिवऋषिः त्रिष्टुप्छन्दः श्रीलक्ष्मीनारायणदेवता श्रीं बीजं ह्रीं शक्तिः ॐ कीलकं भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः। अथ ध्यानम्। पूर्णेन्दुवदनं पीतवसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे। अथ कवचम्। ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहं ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः। हसौः नेत्रेवता लक्ष्मी गोविन्दो जगतां पतिः। ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः। श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः। लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः। नारायणाय बाहु मे पातु लक्ष्मी गदाग्रजः। नमः पार्श्वौ सदा पातु लक्ष्मीनन्दैकनन्दनः। अं आं इं ईं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः। उं ऊं ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः। ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं हंसौः लक्ष्मी नृसिंहकः। ॐ औं अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः। कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः। चं छं जं झं पातु शिश्नं लक्ष्मी लक्ष्मीश्वरः प्रभुः। टं ठं डं ढं कटिं पातु नारायणाय नायकः। तं थं दं धं पातु चोरु नमो लक्ष्मी जगत्पतिः। पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः। यं रं लं वं पातु जङ्घे हसौः लक्ष्मी गदाधरः। शं सं शं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत्। लं छ पादौ सदा पातु मूलं लक्ष्मी सहस्रपात्। गं यं णं नं मं मे पातु लक्ष्मी सह सकलं वपुः। इन्द्रो मां पूर्वतः पातु वह्निर्वह्नौ सदावतु। यमो मां दक्षिणे पातु नैऋत्यां निरृतिश्च मां। वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरुत्। उत्तरे धनदः पायादैशान्यामीशरोऽवतु। वज्रशक्तिदण्डखड्गपाशयष्टिध्वजाङ्किताः शशूलाः सर्वदा पान्तु दिगीशाः परमार्थदाः। अनन्तः पात्वधो नित्यमूर्ध्वे ब्रह्मावताच्च मां। दशदिक्षु सदा पातु लक्ष्मीनारायणप्रभुः। प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः। दामोदरोऽवतात् सत्यं निषादौ नरसिंहकः। सङ्कर्षणो अर्धरात्रे व्यात्रभाते व्यात्रिविक्रमः। अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः। रणे राजकुले द्यूते विवाते शत्रुसङ्कटे। ॐ ह्रीं हसौः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु। ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः। ह्रीं ह्रीं हा हा हसौः हस हसौः वह्नेर्वतान्माधवः। ह्रीं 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 जलपर्वताग्निभयतः पायादनन्तो विभुः। श्रीं श्रीं शशशाललं प्रतिदिनं लक्ष्मीधवः पातु माम्। इतीदं कवचं दिव्यं वज्रपञ्जरकाभिधं लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां दशावारं पठेद्रात्रौ रतान्ते वैष्णवोत्तमः। स्वप्ने वरप्रदं पश्येल्लक्ष्मीनारायणं सुधीः। त्रिसन्ध्यं यः पठेन्नित्यं कवचं मन्मुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः। महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपरितस्तूर्णं लभेद्मोक्षं स साधकः। गन्धाष्टकेन विलिखेद्द्रवौ भूर्जे जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत्। धारयेद्गुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्यासु कल्याणी गृहमाविशेत्। वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना सा बध्नीयान् कण्ठदेशे लभेत् पुत्रांश्चिरायुषः। गुरुपदे सतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्ष्यपुरश्चर्या फलमाप्नोति साधकः। बहुनोक्तेन किं देवी कवचस्यास्य पार्वती विनानेन न सिद्धिः स्यान्मन्त्रस्यास्य महेश्वरी। सर्वागमरहस्याढ्यं तत्त्वात् तत्त्वं परात्परम् अभक्ताय न दातव्यं कुचैलाय दुरात्मने। दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं। वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत्। वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत्। श्रीरुद्रयामले तन्त्रे श्रीदेवीरहस्ये लक्ष्मीनारायणकवचं सम्पूर्णम्। प्रदोषस्तोत्राष्टकं श्रीगणेशाय नमः। सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि। संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा। येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये। एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरादरिद्राः। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसोऽङ्घ्रिसरोजपूजां। नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके। कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे। नृत्यं विधातुमभिवाञ्छति शूलपाणौ देवाः प्रदोषसमयेऽनुभजन्ति सर्वे। वाग्देवी धृतवल्लकी शतमखो वेणुं दधत्पद्मज स्थालो निद्रकरो रमा भगवती गेयप्रयोगान्विता। विष्णुः सान्द्रमृदङ्गवादनपटुर्देवाः समन्तात् स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपतिम्। गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवराप्सरसां गणाश्च येऽन्ये त्रिलोकनिलया सह भूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्था। अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्याः। तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुराधिनाथाः। एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिग्रहैर्वयो निन्ये न दानाद्यैः सुकर्मभिः। अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणां यातु शङ्करं। तद्दोषपरिहारार्थं शरणां यातु शङ्करम्। श्रीचिदम्बरेश स्तोत्रम्। ॐ कृपासमुद्रं सुमुखं त्रिनेत्रं जटाधरं पार्वती वामभागं सदाशिवं रुद्रमनन्तरूपं चिदम्बरेशं हृदि भावयामि। वाचामतीतं फणिभूषणाङ्गं गणेशतातं धनदस्य मित्रं कन्दर्पनाशं कमलोत्पलाक्षं चिदम्बरेशं हृदि भावयामि। रमेशवन्द्यं रजताद्रिनाथं श्रीवामदेवं भवदुःखनाशं रक्षाकरं राक्षसपीडितानां चिदम्बरेशं हृदि भावयामि। देवादिदेवं जगदेकनाथं देवेशवन्द्यं शशिखण्डचूडं गौरीसमेतं कृतविघ्नदक्षं चिदम्बरेशं हृदि भावयामि। वेदान्तवेद्यं सुरवैरिविघ्नं शुभप्रदं भक्तिमदन्तराणां कालान्तकं श्रीकरुणाकटाक्षं चिदम्बरेशं हृदि भावयामि। हेमाद्रिचापं त्रिगुणात्मभावं गुहात्मजं व्याघ्रपुरीशमाद्यं श्मशानवासं वृषवाहनस्थं चिदम्बरेशं हृदि भावयामि। आद्यन्तशून्यं त्रिपुरारिमीशं नन्दीसमुख्यस्तुतवैभवाढ्यं समस्तदेवैः परिपूजिताङ्घ्रिं चिदम्बरेशं हृदि भावयामि। तमेव भान्तं ह्यनुभाति सर्वम् अनेकरूपं परमार्थमेकं पिनाकपाणिं भवनाशहेतुं चिदम्बरेशं हृदि भावयामि। विश्वेश्वरं नित्यमनन्तमाद्यं त्रिलोचनं चन्द्रकलावतंसं पतिं पशूनां हृदि सन्निविष्टं चिदम्बरेशं हृदि भावयामि। विश्वाधिकं विष्णुमुखैरुपास्यं त्रिलोचनं पञ्चमुखं प्रसन्नं उमापतिं पापहरं प्रशान्तं चिदम्बरेशं हृदि भावयामि। कर्पूरगात्रं कमनीयनेत्रं कंसारिमित्रं कमलेन्दुवक्त्रं कन्दर्पगात्रं कमलेशमित्रं चिदम्बरेशं हृदि भावयामि। विशालनेत्रं परिपूर्णगात्रं गौरीकलत्रं हरिदम्बरेशं कुबेरमित्रं जगतः पवित्रं चिदम्बरेशं हृदि भावयामि। कल्याणमूर्तिं कनकाद्रिचापं कान्तासमाक्रान्तनिजर्धदेहं कपर्दिनं कामरिपुं पुरारिं चिदम्बरेशं हृदि भावयामि। कल्पान्तकालाहितचण्डनृत्तं समस्तवेदान्तवचो निगूढम् अयुग्मनेत्रं गिरिजासहायं चिदम्बरेशं हृदि भावयामि। दिगम्बरं शङ्खसिताल्पहासं कपालिनं शूलिनमप्रमेयं नागात्मजावक्त्रपयोजसूर्यं चिदम्बरेशं हृदि भावयामि। सदाशिवं सत्पुरुषैरनेकैः सदार्चितं श्यामशिरस्सुगीतं वैयाग्रचर्माम्बरमुग्रमीशं चिदम्बरेशं हृदि भावयामि। चिदम्बरस्य स्तवनं पठेद्यः प्रदोषकाले सुपुमान् सधन्यः भोगानशेषाननुभूय भूयः सायुज्यमप्येति चिदम्बरस्य सायुज्यमप्येति चिदम्बरस्य। श्रीचिदम्बरेश्वरस्तोत्रं सम्पूर्णम्। श्रीलक्ष्मीनारायणकवचं। श्रीगणेशाय नमः। श्रीभैरव उवाच। अधुना देवि वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया। श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः। यं धृत्वा भगवान् देवः प्रसीदति परः पुमान्। यस्य धारणमात्रेण ब्रह्मालोकपितामहः। ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः। सूर्यस्तेजो निधिर्देवी चन्द्रमस्तारकेश्वरः। वायुश्च बलवान् लोके वरुणो यादसां पतिः। कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः। यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान्। जघान रावणादीश्च किं वक्ष्येऽहमतः परं। कवचस्यास्य सुभगे कथितोऽयं मुनिः शिवः। त्रिष्टुप्छन्दो देवता च लक्ष्मीनारायणो मतः। रमाबीजं पराशक्तिस्तारं कीलकमीश्वरी। भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः। ॐ अस्य श्रीलक्ष्मीनारायणकवचस्य शिवऋषिः त्रिष्टुप्छन्दः श्रीलक्ष्मीनारायणदेवता श्रीं बीजं ह्रीं शक्तिः ॐ कीलकं भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः। अथ ध्यानम्। पूर्णेन्दुवदनं पीतवसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे। अथ कवचम्। ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहं ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः। हसौः नेत्रेवता लक्ष्मी गोविन्दो जगतां पतिः। ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः। श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः। लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः। नारायणाय बाहु मे पातु लक्ष्मी गदाग्रजः। नमः पार्श्वौ सदा पातु लक्ष्मीनन्दैकनन्दनः। अं आं इं ईं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः। उं ऊं ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः। ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं हंसौः लक्ष्मी नृसिंहकः। ॐ औं अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः। कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः। चं छं जं झं पातु शिश्नं लक्ष्मी लक्ष्मीश्वरः प्रभुः। टं ठं डं ढं कटिं पातु नारायणाय नायकः। तं थं दं धं पातु चोरु नमो लक्ष्मी जगत्पतिः। पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः। यं रं लं वं पातु जङ्घे हसौः लक्ष्मी गदाधरः। शं सं शं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत्। लं छ पादौ सदा पातु मूलं लक्ष्मी सहस्रपात्। ङं ञं णं नं मं मे पातु लक्ष्मी सह सकलं वपुः। इन्द्रो मां पूर्वतः पातु वह्निर्वह्नौ सदावतु। यमो मां दक्षिणे पातु नैऋत्यां निरृतिश्च मां। वरुणः पश्चिमे व्यान्मां वायव्येऽवतु मां मरुत्। उत्तरे धनदः पायादैशान्यामि सरोवतु। वज्रशक्तिदण्डखड्गपाशयष्टिध्वजाङ्किताः शशूलाः सर्वदा पान्तु दिगीशाः परमार्थदाः। अनन्तः पात्वधो नित्यमूर्ध्वे ब्रह्मावताच्च मां। दशदिक्षु सदा पातु लक्ष्मीनारायणप्रभुः। प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः। दामोदरोऽवतात् सत्यं निषादौ नरसिंहकः। सङ्कर्षणो अर्धरात्रे व्यात्रभाते व्यात्रिविक्रमः। अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः। रणे राजकुले द्यूते विवाते शत्रुसङ्कटे। ॐ ह्रीं हसौः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु। ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः। ह्रीं ह्रीं हा हा हसौः हस हसौः वह्निर्वतान्माधवः। ह्रीं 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 जलपर्वताग्निभयतः पायादनन्तो विभुः। श्रीं श्रीं शशशाललं प्रतिदिनं लक्ष्मीधवः पातु माम्। इतीदं कवचं दिव्यं वज्रपञ्जरकाभिधं लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां दशावारं पठेद्रात्रौ रतान्ते वैष्णवोत्तमः। स्वप्ने वरप्रदं पश्येल्लक्ष्मीनारायणं सुधीः। त्रिसन्ध्यं यः पठेन्नित्यं कवचं मन्मुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः। महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपरितस्तूर्णं लभेद्मोक्षं ससाधकः। गन्धाष्टकेन विलिखेद्द्रवौ भूर्जे जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत्। धारयेद्गुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरन्। रणे रिपुन् विजित्यासु कल्याणी गृहमाविशेत्। वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना सा बध्नीयान् कण्ठदेशे लभेत् पुत्रांश्चिरायुषः। गुरुपदेशतो धृत्वा गुरुं ध्यात्वा मनुं जपन्। वर्णलक्ष्यपुरश्चर्यफलमाप्नोति साधकः। बहुनोक्तेन किं देवी कवचस्यास्य पार्वती। विनानेन न सिद्धिः स्यान्मन्त्रस्यास्य महेश्वरी। सर्वागमरहस्याढ्यं तत्त्वात् तत्त्वं परात्परम्। अभक्ताय न दातव्यं कुचैलाय दुरात्मने। दीक्षिताय कुलीनाय स्वशिष्याय महात्मने। महाचीनपदस्थाय दातव्यं कवचोत्तमं। गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं। वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत्। वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत्। श्रीरुद्रयामले तन्त्रे श्रीदेवीरहस्ये लक्ष्मीनारायणकवचं सम्पूर्णम्। प्रदोषस्तोत्राष्टकम्। श्रीगणेशाय नमः। सत्यं ब्रवीमि परलोकहितं ब्रवीमि। सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि। संसारमुल्बणमसारमवाप्य जन्तोः शारोऽयमीश्वरपदाम्बुरुहस्य सेवा। येनार्चयन्ति गिरिशं समये प्रदोषे। येनार्चितं शिवमपि प्रणमन्ति चान्ये। एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरादरिद्राः। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसोऽङ्घ्रिसरोजपूजाम्। नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके। कैलासशैलभुवने त्रिजगज्जनित्रीं। गौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शूलपाणौ। देवाः प्रदोषसमयेऽनुभजन्ति सर्वे। वाग्देवी धृतवल्लकी शतमखो वेणुं दधत्पद्मज स्थालो निद्रकरो रमा भगवती गेयप्रयोगान्विता। विष्णुः सान्द्रमृदङ्गवादनपटुर्देवाः समन्तात् स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपतिम्। गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवराप्सरसां गणाश्च येऽन्ये त्रिलोकनिलया सह भूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः। अतः प्रदोषे शिव एक एव पूज्योत्थनान्ये हरिपद्मजाद्याः। तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुराधिनाथाः। एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिग्रहैर्वयो निन्ये न दानाद्यैः सुकर्मभिः। अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणां यातु शङ्करं। तद्दोषपरिहारार्थं शरणां यातु शङ्करम्। श्रीचिदम्बरेश स्तोत्रम्। ॐ कृपासमुद्रं सुमुखं त्रिनेत्रं जटाधरं पार्वती वामभागं सदाशिवं रुद्रमनन्तरूपं चिदम्बरेशं हृदि भावयामि। वाचामतीतं फणिभूषणाङ्गं गणेशतातं धनदस्य मित्रं कन्दर्पनाशं कमलोत्पलाक्षं चिदम्बरेशं हृदि भावयामि। रमेशवन्द्यं रजताद्रिनाथं श्रीवामदेवं भवदुःखनाशं रक्षाकरं राक्षसपीडितानां चिदम्बरेशं हृदि भावयामि। देवादिदेवं जगदेकनाथं देवेशवन्द्यं शशिखण्डचूडं गौरीसमेतं कृतविघ्नदक्षं चिदम्बरेशं हृदि भावयामि। वेदान्तवेद्यं सुरवैरिविघ्नं शुभप्रदं भक्तिमदन्तराणां कालान्तकं श्रीकरुणाकटाक्षं चिदम्बरेशं हृदि भावयामि। हेमाद्रिचापं त्रिगुणात्मभावं गुहात्मजं व्याघ्रपुरीशमाद्यं श्मशानवासं वृषवाहनस्थं चिदम्बरेशं हृदि भावयामि। आद्यन्तशून्यं त्रिपुरारिमीशं नन्दीसमुख्यस्तुतवैभवाढ्यं समस्तदेवैः परिपूजिताङ्घ्रिं चिदम्बरेशं हृदि भावयामि। तमेव भान्तं ह्यनुभाति सर्वम् अनेकरूपं परमार्थमेकं पिनाकपाणिं भवनाशहेतुं चिदम्बरेशं हृदि भावयामि। विश्वेश्वरं नित्यमखिलात्मरूपं नित्यमनन्तमाद्यं त्रिलोचनं चन्द्रकलावतंसं पतिं पशूनां हृदि सन्निविष्टं चिदम्बरेशं हृदि भावयामि। विश्वाधिकं विष्णुमुखैरुपास्यं त्रिलोचनं पञ्चमुखं प्रसन्नं उमापतिं पापहरं प्रशान्तं चिदम्बरेशं हृदि भावयामि। कर्पूरगात्रं कमनीयनेत्रं कंसारिमित्रं कमलेन्दुवक्त्रं कन्दर्पगात्रं कमलेशमित्रं चिदम्बरेशं हृदि भावयामि। विशालनेत्रं परिपूर्णगात्रं गौरीकलत्रं हरिदम्बरेशं कुबेरमित्रं जगतः पवित्रं चिदम्बरेशं हृदि भावयामि। कल्याणमूर्तिं कनकाद्रिचापं कान्तासमाक्रान्तनिजर्धदेहं कपर्दिनं कामरिपुं पुरारिं चिदम्बरेशं हृदि भावयामि। कल्पान्तकालाहितचण्डनृत्तं समस्तवेदान्तवचो निगूढम् अयुग्मनेत्रं गिरिजासहायं चिदम्बरेशं हृदि भावयामि। दिगम्बरं शङ्खसिताल्पहासं कपालिनं शूलिनमप्रमेयं नागात्मजावक्त्रपयोजसूर्यं चिदम्बरेशं हृदि भावयामि। सदाशिवं सत्पुरुषैरनेकैः सदार्चितं श्यामशिरस्सुगीतं वैयाग्रचर्माम्बरमुग्रमीशं चिदम्बरेशं हृदि भावयामि। चिदम्बरस्य स्तवनं पठेद्यः प्रदोषकाले सुपुमान् सधन्यः भोगानशेषाननुभूय भूयः सायुज्यमप्येति चिदम्बरस्य सायुज्यमप्येति चिदम्बरस्य। श्रीचिदम्बरेश्वरस्तोत्रं सम्पूर्णम्। श्रीलक्ष्मीनारायणकवचं। श्रीगणेशाय नमः। श्रीभैरव उवाच। अधुना देवि वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया। श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः। यं धृत्वा भगवान् देवः प्रसीदति परः पुमान्। यस्य धारणमात्रेण ब्रह्मालोकपितामहः। ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः। सूर्यस्तेजो निधिर्देवी चन्द्रमस्तारकेश्वरः। वायुश्च बलवान् लोके वरुणो यादसां पतिः। कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः। यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान्। जघान रावणादीश्च किं वक्ष्येऽहमतः परम्। कवचस्यास्य सुभगे कथितोऽयं मुनिः शिवः। त्रिष्टुप्छन्दो देवता च लक्ष्मीनारायणो मतः। रमाबीजं पराशक्तिस्तारं कीलकमीश्वरी। भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः। ॐ अस्य श्रीलक्ष्मीनारायणकवचस्य शिवऋषिः त्रिष्टुप्छन्दः श्रीलक्ष्मीनारायणदेवता श्रीं बीजं ह्रीं शक्तिः ॐ कीलकं भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः। अथ ध्यानम्। पूर्णेन्दुवदनं पीतवसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे। अथ कवचम्। ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहं। ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः। हसौः नेत्रेवता लक्ष्मी गोविन्दो जगतां पतिः। ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः। श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः। लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः। नारायणाय बाहू मे पातु लक्ष्मी गदाग्रजः। नमः पार्श्वौ सदा पातु लक्ष्मीनन्दैकनन्दनः। अं आं इं ईं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः। उं ऊं ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः। ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं हंसौः लक्ष्मी नृसिंहकः। ॐ औं अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः। कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः। चं छं जं झं पातु शिश्नं लक्ष्मी लक्ष्मीश्वरः प्रभुः। टं ठं डं ढं कटिं पातु नारायणाय नायकः। तं थं दं धं पातु चोरु नमो लक्ष्मी जगत्पतिः। पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः। यं रं लं वं पातु जङ्घे हसौः लक्ष्मी गदाधरः। शं सं शं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत्। लं छ पादौ सदा पातु मूलं लक्ष्मी सहस्रपात्। गं ञं णं नं मं मे पातु लक्ष्मी सह सकलं वपुः। इन्द्रो मां पूर्वतः पातु वह्निर्वह्नौ सदावतु। यमो मां दक्षिणे पातु नैऋत्यां निरृतिश्च मां। वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरुत्। उत्तरे धनदः पायादैशान्यामि सरोवतु। वज्रशक्तिदण्डखड्गपाशयष्टिध्वजाङ्किताः शशूलाः सर्वदा पान्तु दिगीशाः परमार्थदाः। अनन्तः पात्वधो नित्यमूर्ध्वे ब्रह्मावताच्च मां। दशदिक्षु सदा पातु लक्ष्मीनारायणप्रभुः। प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः। दामोदरोऽवतात् सत्यं निषादौ नरसिंहकः। सङ्कर्षणो अर्धरात्रे व्यात्रभाते व्यात्रिविक्रमः। अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः। रणे राजकुले द्यूते विवाते शत्रुसङ्कटे। ॐ ह्रीं हसौः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु। ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः। ह्रीं ह्रीं हा हा हसौः हस हसौः वह्निर्वतान्माधवः। ह्रीं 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 जलपर्वताग्निभयतः पायादनन्तो विभुः। श्रीं श्रीं शशशाललं प्रतिदिनं लक्ष्मीधवः पातु माम्। इतीदं कवचं दिव्यं वज्रपञ्जरकाभिधं लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां दशावारं पठेद्रात्रौ रतान्ते वैष्णवोत्तमः। स्वप्ने वरप्रदं पश्येल्लक्ष्मीनारायणं सुधीः। त्रिसन्ध्यं यः पठेन्नित्यं कवचं मन्मुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः। महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपरितस्तूर्णं लभेद्मोक्षं स साधकः। गन्धाष्टकेन विलिखेद्द्रवौ भूर्जे जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत्। धारयेद्गुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरन्। रणे रिपुन् विजित्यासु कल्याणी गृहमाविशेत्। वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना सा बध्नीयान् कण्ठदेशे लभेत् पुत्रांश्चिरायुषः। गुरुपदे सतो धृत्वा गुरुं ध्यात्वा मनुं जपन्। वर्णलक्ष्यपुरश्चर्या फलमाप्नोति साधकः। बहुनोक्तेन किं देवी कवचस्यास्य पार्वती। विनानेन न सिद्धिः स्यान्मन्त्रस्यास्य महेश्वरी। सर्वागमरहस्याढ्यं तत्त्वात् तत्त्वं परात्परम्। अभक्ताय न दातव्यं कुचैलाय दुरात्मने। दीक्षिताय कुलीनाय स्वशिष्याय महात्मने। महाचीनपदस्थाय दातव्यं कवचोत्तमं। गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं। वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत्। वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत्। श्रीरुद्रयामले तन्त्रे श्रीदेवी रहस्ये। लक्ष्मीनारायणकवचं सम्पूर्णम्। प्रदोषस्तोत्राष्टकं श्रीगणेशाय नमः। सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा। येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये। एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरादरिद्राः। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसोऽङ्घ्रिसरोजपूजां। नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके। कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे। नृत्यं विधातुमभिवाञ्छति शूलपाणौ देवाः प्रदोषसमयेऽनुभजन्ति सर्वे। वाग्देवी धृतवल्लकी शतमखो वेणुं दधत्पद्मज स्थालो निद्रकरो रमा भगवती गेयप्रयोगान्विता। विष्णुः सान्द्रमृदङ्गवादनपटुर्देवाः समन्तात् स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपतिम्। गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवराप्सरसां गणाश्च येऽन्ये त्रिलोकनिलया सह भूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्था। अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्याः। तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुराधिनाथाः। एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिग्रहैर्वयो निन्ये न दानाद्यैः सुकर्मभिः। अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणां यातु शङ्करं। तद्दोषपरिहारार्थं शरणां यातु शङ्करम्। श्रीचिदम्बरेश स्तोत्रम्। ॐ कृपासमुद्रं सुमुखं त्रिनेत्रं जटाधरं पार्वती वामभागं सदाशिवं रुद्रमनन्तरूपं चिदम्बरेशं हृदि भावयामि। वाचामतीतं फणिभूषणाङ्गं गणेशतातं धनदस्य मित्रं कन्दर्पनाशं कमलोत्पलाक्षं चिदम्बरेशं हृदि भावयामि। रमेशवन्द्यं रजताद्रिनाथं श्रीवामदेवं भवदुःखनाशं रक्षाकरं राक्षसपीडितानां चिदम्बरेशं हृदि भावयामि। देवादिदेवं जगदेकनाथं देवेशवन्द्यं शशिखण्डचूडं गौरीसमेतं कृतविघ्नदक्षं चिदम्बरेशं हृदि भावयामि। वेदान्तवेद्यं सुरवैरिविघ्नं शुभप्रदं भक्तिमदन्तराणां कालान्तकं श्रीकरुणाकटाक्षं चिदम्बरेशं हृदि भावयामि। हेमाद्रिचापं त्रिगुणात्मभावं गुहात्मजं व्याघ्रपुरीशमाद्यं श्मशानवासं वृषवाहनस्थं चिदम्बरेशं हृदि भावयामि। आद्यन्तशून्यं त्रिपुरारिमीशं नन्दीसमुख्यस्तुतवैभवाढ्यं समस्तदेवैः परिपूजिताङ्घ्रिं चिदम्बरेशं हृदि भावयामि। तमेव भान्तं ह्यनुभाति सर्वम् अनेकरूपं परमार्थमेकं पिनाकपाणिं भवनाशहेतुं चिदम्बरेशं हृदि भावयामि। विश्वेश्वरं नित्यमनन्तमाद्यं त्रिलोचनं चन्द्रकलावतंसं पतिं पशूनां हृदि सन्निविष्टं चिदम्बरेशं हृदि भावयामि। विश्वाधिकं विष्णुमुखैरुपास्यं त्रिलोचनं पञ्चमुखं प्रसन्नं उमापतिं पापहरं प्रशान्तं चिदम्बरेशं हृदि भावयामि। कर्पूरगात्रं कमनीयनेत्रं कंसारिमित्रं कमलेन्दुवक्त्रं कन्दर्पगात्रं कमलेशमित्रं चिदम्बरेशं हृदि भावयामि। विशालनेत्रं परिपूर्णगात्रं गौरीकलत्रं हरिदम्बरेशं कुबेरमित्रं जगतः पवित्रं चिदम्बरेशं हृदि भावयामि। कल्याणमूर्तिं कनकाद्रिचापं कान्तासमाक्रान्तनिजर्धदेहं कपर्दिनं कामरिपुं पुरारिं चिदम्बरेशं हृदि भावयामि। कल्पान्तकालाहितचण्डनृत्तं समस्तवेदान्तवचो निगूढम् अयुग्मनेत्रं गिरिजासहायं चिदम्बरेशं हृदि भावयामि। दिगम्बरं शङ्खसिताल्पहासं कपालिनं शूलिनमप्रमेयं नागात्मजावक्त्रपयोजसूर्यं चिदम्बरेशं हृदि भावयामि। सदाशिवं सत्पुरुषैरनेकैः सदार्चितं श्यामशिरस्सुगीतं वैयाग्रचर्माम्बरमुग्रमीशं चिदम्बरेशं हृदि भावयामि। चिदम्बरस्य स्तवनं पठेद्यः प्रदोषकाले सुपुमान् सधन्यः भोगानशेषाननुभूय भूयः सायुज्यमप्येति चिदम्बरस्य सायुज्यमप्येति चिदम्बरस्य। श्रीचिदम्बरेश्वरस्तोत्रं सम्पूर्णम्। श्रीलक्ष्मीनारायणकवचम्। श्रीगणेशाय नमः। श्रीभैरव उवाच। अधुना देवि वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया। श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः। यं धृत्वा भगवान् देवः प्रसीदति परः पुमान्। यस्य धारणमात्रेण ब्रह्मालोकपितामहः। ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः। सूर्यस्तेजो निधिर्देवी चन्द्रमस्तारकेश्वरः। वायुश्च बलवान् लोके वरुणो यादसां पतिः। कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः। यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान्। जघान रावणादीश्च किं वक्ष्येऽहमतः परं। कवचस्यास्य सुभगे कथितोऽयं मुनिः शिवः। त्रिष्टुप्छन्दो देवता च लक्ष्मीनारायणो मतः। रमाबीजं पराशक्तिस्तारं कीलकमीश्वरी। भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः। ॐ अस्य श्रीलक्ष्मीनारायणकवचस्य शिवऋषिः त्रिष्टुप्छन्दः श्रीलक्ष्मीनारायणदेवता श्रीं बीजं ह्रीं शक्तिः ॐ कीलकं भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः। अथ ध्यानम्। पूर्णेन्दुवदनं पीतवसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे। अथ कवचम्। ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहं ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः। हसौः नेत्रेवता लक्ष्मी गोविन्दो जगतां पतिः। ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः। श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः। लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः। नारायणाय बाहु मे पातु लक्ष्मी गदाग्रजः। नमः पार्श्वौ सदा पातु लक्ष्मी नन्दैकनन्दनः। अं आं इं ईं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः। उं ऊं ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः। ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं हंसौः लक्ष्मी नृसिंहकः। ॐ औं अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः। कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः। चं छं जं झं पातु शिश्नं लक्ष्मी लक्ष्मीश्वरः प्रभुः। टं ठं डं ढं कटिं पातु नारायणाय नायकः। तं थं दं धं पातु चोरु नमो लक्ष्मी जगत्पतिः। पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः। यं रं लं वं पातु जङ्घे हसौः लक्ष्मी गदाधरः। शं सं शं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत्। लं छ पादौ सदा पातु मूलं लक्ष्मी सहस्रपात्। गं यं णं नं मं मे पातु लक्ष्मी सह सकलं वपुः। इन्द्रो मां पूर्वतः पातु वह्निर्वह्नौ सदावतु। यमो मां दक्षिणे पातु नैऋत्यां निरृतिश्च मां। वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरुत्। उत्तरे धनदः पायादैशान्यामि सरोवतु। वज्रशक्तिदण्डखड्गपाशयष्टिध्वजाङ्किताः शशूलाः सर्वदा पान्तु दिगीशाः परमार्थदाः। अनन्तः पात्वधो नित्यमूर्ध्वे ब्रह्मावताच्च मां। दशदिक्षु सदा पातु लक्ष्मीनारायणप्रभुः। प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः। दामोदरोऽवतात् सत्यं निषादौ नरसिंहकः। सङ्कर्षणो अर्धरात्रे व्यात्रभाते व्यात्रिविक्रमः। अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः। रणे राजकुले द्यूते विवाते शत्रुसङ्कटे। ॐ ह्रीं हसौः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु। ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः। ह्रीं ह्रीं हा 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 हसौः हस हसौः वह्निर्वतान्माधवः। ह्रीं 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 जलपर्वताग्निभयतः पायादनन्तो विभुः। श्रीं श्रीं शशशाललं प्रतिदिनं लक्ष्मीधवः पातु माम्। इतीदं कवचं दिव्यं वज्रपञ्जरकाभिधं लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां दशावारं पठेद्रात्रौ रतान्ते वैष्णवोत्तमः। स्वप्ने वरप्रदं पश्येल्लक्ष्मीनारायणं सुधीः। त्रिसन्ध्यं यः पठेन्नित्यं कवचं मन्मुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः। महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपरितस्तूर्णं लभेद्मोक्षं स साधकः। गन्धाष्टकेन विलिखेद्द्रवौ भूर्जे जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत्। धारयेद्गुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्यासु कल्याणी गृहमाविशेत्। वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना सा बध्नीयान् कण्ठदेशे लभेत् पुत्रांश्चिरायुषः। गुरुपदे सतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्ष्यपुरश्चर्या फलमाप्नोति साधकः। बहुनोक्तेन किं देवी कवचस्यास्य पार्वती विनानेन न सिद्धिः स्यान्मन्त्रस्यास्य महेश्वरी। सर्वागमरहस्याढ्यं तत्त्वात् तत्त्वं परात्परम् अभक्ताय न दातव्यं कुचैलाय दुरात्मने। दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं। गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत्। वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत्। श्रीरुद्रयामले तन्त्रे श्रीदेवीरहस्ये लक्ष्मीनारायणकवचं सम्पूर्णम्। प्रदोषस्तोत्राष्टकं श्रीगणेशाय नमः। सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि। संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा। येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये। एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरादरिद्राः। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसोऽङ्घ्रिसरोजपूजां। नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके। कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे। नृत्यं विधातुमभिवाञ्छति शूलपाणौ देवाः प्रदोषसमयेऽनुभजन्ति सर्वे। वाग्देवी धृतवल्लकी शतमखो वेणुं दधत्पद्मज स्थालो निद्रकरो रमा भगवती गेयप्रयोगान्विता। विष्णुः सान्द्रमृदङ्गवादनपटुर्देवाः समन्तात् स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपतिम्। गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवराप्सरसां गणाश्च येऽन्ये त्रिलोकनिलया सह भूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्था। अतः प्रदोषे शिव एक एव पूज्योत्थनान्ये हरिपद्मजाद्याः। तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुराधिनाथाः। एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिग्रहैर्वयो निन्ये न दानाद्यैः सुकर्मभिः। अतो दारिद्र्यमापन्नः। पुत्रस्ते द्विजभामिनी। तद्दोषपरिहारार्थं शरणं यातु शङ्करं। तद्दोषपरिहारार्थं शरणं यातु शङ्करम्। श्रीचिदम्बरेशस्तोत्रम्। ॐ कृपासमुद्रं सुमुखं त्रिनेत्रं जटाधरं पार्वती वामभागं सदाशिवं रुद्रमनन्तरूपं चिदम्बरेशं हृदि भावयामि। वाचामतीतं फणिभूषणाङ्गं गणेशतातं धनदस्य मित्रं कन्दर्पनाशं कमलोत्पलाक्षं चिदम्बरेशं हृदि भावयामि। रमेशवन्द्यं रजताद्रिनाथं श्रीवामदेवं भवदुःखनाशं रक्षाकरं राक्षसपीडितानां चिदम्बरेशं हृदि भावयामि। देवादिदेवं जगदेकनाथं देवेशवन्द्यं शशिखण्डचूडं गौरीसमेतं कृतविघ्नदक्षं चिदम्बरेशं हृदि भावयामि। वेदान्तवेद्यं सुरवैरिविघ्नं शुभप्रदं भक्तिमदन्तराणां कालान्तकं श्रीकरुणाकटाक्षं चिदम्बरेशं हृदि भावयामि। हेमाद्रिचापं त्रिगुणात्मभावं गुहात्मजं व्याघ्रपुरीशमाद्यं श्मशानवासं वृषवाहनस्थं चिदम्बरेशं हृदि भावयामि। आद्यन्तशून्यं त्रिपुरारिमीशं नन्दीसमुख्यस्तुतवैभवाढ्यं समस्तदेवैः परिपूजिताङ्घ्रिं चिदम्बरेशं हृदि भावयामि। तमेव भान्तं ह्यनुभाति सर्वम् अनेकरूपं परमार्थमेकं पिनाकपाणिं भवनाशहेतुं चिदम्बरेशं हृदि भावयामि। विश्वेश्वरं नित्यमनन्तमाद्यं त्रिलोचनं चन्द्रकलावतंसं पतिं पशूनां हृदि सन्निविष्टं चिदम्बरेशं हृदि भावयामि। विश्वाधिकं विष्णुमुखैरुपास्यं त्रिलोचनं पञ्चमुखं प्रसन्नं उमापतिं पापहरं प्रशान्तं चिदम्बरेशं हृदि भावयामि। कर्पूरगात्रं कमनीयनेत्रं कंसारिमित्रं कमलेन्दुवक्त्रं कन्दर्पगात्रं कमलेशमित्रं चिदम्बरेशं हृदि भावयामि। विशालनेत्रं परिपूर्णगात्रं गौरीकलत्रं हरिदम्बरेशं कुबेरमित्रं जगतः पवित्रं चिदम्बरेशं हृदि भावयामि। कल्याणमूर्तिं कनकाद्रिचापं कान्तासमाक्रान्तनिजर्धदेहं कपर्दिनं कामरिपुं पुरारिं चिदम्बरेशं हृदि भावयामि। कल्पान्तकालाहितचण्डनृत्तं समस्तवेदान्तवचो निगूढम् अयुग्मनेत्रं गिरिजासहायं चिदम्बरेशं हृदि भावयामि। दिगम्बरं शङ्खसिताल्पहासं कपालिनं शूलिनमप्रमेयं नागात्मजावक्त्रपयोजसूर्यं चिदम्बरेशं हृदि भावयामि। सदाशिवं सत्पुरुषैरनेकैः सदार्चितं श्यामशिरस्सुगीतं वैयाग्रचर्माम्बरमुग्रमीशं चिदम्बरेशं हृदि भावयामि। चिदम्बरस्य स्तवनं पठेद्यः प्रदोषकाले सुपुमान् सधन्यः भोगानशेषाननुभूय भूयः सायुज्यमप्येति चिदम्बरस्य सायुज्यमप्येति चिदम्बरस्य। श्रीचिदम्बरेश्वरस्तोत्रं सम्पूर्णम्। श्रीलक्ष्मीनारायणकवचम्। श्रीगणेशाय नमः। श्रीभैरव उवाच। अधुना देवि वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया। श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः। यं धृत्वा भगवान् देवः प्रसीदति परः पुमान्। यस्य धारणमात्रेण ब्रह्मालोकपितामहः। ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः। सूर्यस्तेजो निधिर्देवी चन्द्रमस्तारकेश्वरः। वायुश्च बलवान् लोके वरुणो यादसां पतिः। कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः। यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान्। जघान रावणादीश्च किं वक्ष्येऽहमतः परम्। कवचस्यास्य सुभगे कथितोऽयं मुनिः शिवः। त्रिष्टुप्छन्दो देवता च लक्ष्मीनारायणो मतः। रमाबीजं पराशक्तिस्तारं कीलकमीश्वरी। भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः। ॐ अस्य श्रीलक्ष्मीनारायणकवचस्य शिवऋषिः त्रिष्टुप्छन्दः श्रीलक्ष्मीनारायणदेवता श्रीं बीजं ह्रीं शक्तिः ॐ कीलकं भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः। अथ ध्यानम्। पूर्णेन्दुवदनं पीतवसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे। अथ कवचम्। ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहं ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः। हसौः नेत्रेवता लक्ष्मी गोविन्दो जगतां पतिः। ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः। श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः। लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः। नारायणाय बाहु मे पातु लक्ष्मी गदाग्रजः। नमः पार्श्वौ सदा पातु लक्ष्मीनन्दैकनन्दनः। अं आं इं ईं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः। उं ऊं ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः। ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं हंसौः लक्ष्मी नृसिंहकः। ॐ औं अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः। कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः। चं छं जं झं पातु शिश्नं लक्ष्मी लक्ष्मीश्वरः प्रभुः। टं ठं डं ढं कटिं पातु नारायणाय नायकः। तं थं दं धं पातु चोरु नमो लक्ष्मी जगत्पतिः। पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः। यं रं लं वं पातु जङ्घे हसौः लक्ष्मी गदाधरः। शं सं शं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत्। लं छ पादौ सदा पातु मूलं लक्ष्मी सहस्रपात्। गं यं णं नं मं मे पातु लक्ष्मी सह सकलं वपुः। इन्द्रो मां पूर्वतः पातु वह्निर्वह्नौ सदावतु। यमो मां दक्षिणे पातु नैऋत्यां निरृतिश्च मां। वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरुत्। उत्तरे धनदः पायादैशान्यामि सरोवतु। वज्रशक्तिदण्डखड्गपाशयष्टिध्वजाङ्किताः। सशूलाः सर्वदा पान्तु दिगीशाः परमार्थदाः। अनन्तः पात्वधो नित्यमूर्ध्वे ब्रह्मावताच्च मां दशदिक्षु सदा पातु लक्ष्मीनारायणप्रभुः। प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः। दामोदरोऽवतात् सत्यं निषादौ नरसिंहकः। सङ्कर्षणो अर्धरात्रे व्यात्रभाते व्यात्रिविक्रमः। अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः। रणे राजकुले द्यूते विवाते शत्रुसङ्कटे। ॐ ह्रीं हसौः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु। ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः। ह्रीं ह्रीं हा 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 हसौः हस हसौः वह्नेर्वतान्माधवः। ह्रीं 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 जलपर्वताग्निभयतः पायादनन्तो विभुः। श्रीं श्रीं शशशाललं प्रतिदिनं लक्ष्मीधवः पातु माम्। इतीदं कवचं दिव्यं वज्रपञ्जरकाभिधं लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां दशावारं पठेद्रात्रौ रतान्ते वैष्णवोत्तमः। स्वप्ने वरप्रदं पश्येल्लक्ष्मीनारायणं सुधीः। त्रिसन्ध्यं यः पठेन्नित्यं कवचं मन्मुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः। महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपरितस्तूर्णं लभेद्मोक्षं स साधकः। गन्धाष्टकेन विलिखेद्द्रवौ भूर्जे जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत्। धारयेद्गुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरन्। रणे रिपुन् विजित्यासु कल्याणी गृहमाविशेत्। वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना सा बध्नीयान् कण्ठदेशे लभेत् पुत्रांश्चिरायुषः। गुरुपदे सतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्ष्यपुरश्चर्या फलमाप्नोति साधकः। बहुनोक्तेन किं देवी कवचस्यास्य पार्वती विनानेन न सिद्धिः स्यान्मन्त्रस्यास्य महेश्वरी। सर्वागमरहस्याढ्यं तत्त्वात् तत्त्वं परात्परम् अभक्ताय न दातव्यं कुचैलाय दुरात्मने। दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं। वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत्। वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत्। श्रीरुद्रयामले तन्त्रे श्रीदेवीरहस्ये लक्ष्मीनारायणकवचं सम्पूर्णम्। प्रदोषस्तोत्राष्टकं श्रीगणेशाय नमः। सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि। संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा। येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये। एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरादरिद्राः। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसोऽङ्घ्रिसरोजपूजां। नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके। कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे। नृत्यं विधातुमभिवाञ्छति शूलपाणौ देवाः प्रदोषसमयेऽनुभजन्ति सर्वे। वाग्देवी धृतवल्लकी शतमखो वेणुं दधत्पद्मज। स्थालो निद्रकरो रमा भगवती गेयप्रयोगान्विता। विष्णुः सान्द्रमृदङ्गवादनपटुर्देवाः समन्तात् स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपतिम्। गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवराप्सरसां गणाश्च येऽन्ये त्रिलोकनिलया सह भूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः। अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्याः। तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुराधिनाथाः। एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिग्रहैर्वयो निन्ये न दानाद्यैः सुकर्मभिः। अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणां यातु शङ्करं। तद्दोषपरिहारार्थं शरणां यातु शङ्करम्। श्रीचिदम्बरेश स्तोत्रम्। ॐ कृपासमुद्रं सुमुखं त्रिनेत्रं जटाधरं पार्वती वामभागं सदाशिवं रुद्रमनन्तरूपं चिदम्बरेशं हृदि भावयामि। वाचामतीतं फणिभूषणाङ्गं गणेशतातं धनदस्य मित्रं कन्दर्पनाशं कमलोत्पलाक्षं चिदम्बरेशं हृदि भावयामि। रमेशवन्द्यं रजताद्रिनाथं श्रीवामदेवं भवदुःखनाशं रक्षाकरं राक्षसपीडितानां चिदम्बरेशं हृदि भावयामि। देवादिदेवं जगदेकनाथं देवेशवन्द्यं शशिखण्डचूडं गौरीसमेतं कृतविघ्नदक्षं चिदम्बरेशं हृदि भावयामि। वेदान्तवेद्यं सुरवैरिविघ्नं शुभप्रदं भक्तिमदन्तराणां कालान्तकं श्रीकरुणाकटाक्षं चिदम्बरेशं हृदि भावयामि। हेमाद्रिचापं त्रिगुणात्मभावं गुहात्मजं व्याघ्रपुरीशमाद्यं श्मशानवासं वृषवाहनस्थं चिदम्बरेशं हृदि भावयामि। आद्यन्तशून्यं त्रिपुरारिमीशं नन्दीसमुख्यस्तुतवैभवाढ्यं समस्तदेवैः परिपूजिताङ्घ्रिं चिदम्बरेशं हृदि भावयामि। तमेव भान्तं ह्यनुभाति सर्वम् अनेकरूपं परमार्थमेकं पिनाकपाणिं भवनाशहेतुं चिदम्बरेशं हृदि भावयामि। विश्वेश्वरं नित्यमनन्तमाद्यं त्रिलोचनं चन्द्रकलावतंसं पतिं पशूनां हृदि सन्निविष्टं चिदम्बरेशं हृदि भावयामि। विश्वाधिकं विष्णुमुखैरुपास्यं त्रिलोचनं पञ्चमुखं प्रसन्नं उमापतिं पापहरं प्रशान्तं चिदम्बरेशं हृदि भावयामि। कर्पूरगात्रं कमनीयनेत्रं कंसारिमित्रं कमलेन्दुवक्त्रं कन्दर्पगात्रं कमलेशमित्रं चिदम्बरेशं हृदि भावयामि। विशालनेत्रं परिपूर्णगात्रं गौरीकलत्रं हरिदम्बरेशं कुबेरमित्रं जगतः पवित्रं चिदम्बरेशं हृदि भावयामि। कल्याणमूर्तिं कनकाद्रिचापं कान्तासमाक्रान्तनिजर्धदेहं कपर्दिनं कामरिपुं पुरारिं चिदम्बरेशं हृदि भावयामि। कल्पान्तकालाहितचण्डनृत्तं समस्तवेदान्तवचो निगूढम् अयुग्मनेत्रं गिरिजासहायं चिदम्बरेशं हृदि भावयामि। दिगम्बरं शङ्खसिताल्पहासं कपालिनं शूलिनमप्रमेयं नागात्मजावक्त्रपयोजसूर्यं चिदम्बरेशं हृदि भावयामि। सदाशिवं सत्पुरुषैरनेकैः सदार्चितं श्यामशिरस्सुगीतं वैयाग्रचर्माम्बरमुग्रमीशं चिदम्बरेशं हृदि भावयामि। चिदम्बरस्य स्तवनं पठेद्यः प्रदोषकाले सुपुमान् सधन्यः भोगानशेषाननुभूय भूयः सायुज्यमप्येति चिदम्बरस्य सायुज्यमप्येति चिदम्बरस्य। श्रीचिदम्बरेश्वरस्तोत्रं सम्पूर्णम्।